दिल्ल्यां कृषकान्दोलने प्रदर्शनकारिभिः उपद्रवः कृतः, गतिनिरोधकाः त्रोटिताः, आरक्षकबलेषु च आक्रमणं कृतम्, आरक्षकैः च ससंयमम् आचरितम्। गृहमन्त्रिणा अमितशाहेन प्रकरणम् एनम् आलक्ष्य उच्चस्तरीयोपवेशने समीक्षा कृता। अन्ताराष्ट्रीय मुद्रा कोषेण प्रसारितम् अस्य वित्तीयवर्षस्य आर्थिकपरिदृश्यम्। भारतस्य आर्थिक प्रगतौ च भविष्यति अभूतपूर्ववृद्धिः। 11.5 अनुमानं कृतम्। भारतं च पुनरपि प्राप्स्यति सर्वाधिक तीव्रगत्या आर्थिक प्रगतिपदम्। द्विसप्ततितमे गणतन्त्र दिवसे राजपथे देशस्य संस्कृतिः प्रगतिश्च प्रदर्शिता। सैन्यबलेषु प्रदर्शिता सैन्यबलशक्तिः। प्रथमं वारं राफेल इति योद्धृविमानम् अपि सम्मिलितम् अभूत्। गणतन्त्र दिवसे बांग्लादेशस्य त्रिबलानि अपि भागम् आवहन्। द्वयोः देशयोः प्रधान सम्बन्धेषु नवीनो वर्तते अयम् अध्यायः। बांग्लादेशेन च आमान्यते 50तमः स्वतन्त्रता दिवसः। कोरोना महारोगेण गतदिने संक्रान्तजनानां संख्या अपचीय 10,000 न्यूनतरा अभूत्। मृतकजनानां संख्या अपि अपचिता। देशव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं साम्प्रतं यावत् 20 लक्षाधिक लाभार्थिभ्यः इदं सौविध्यं सुलभायितम्। अभिवादये, अहमस्मि आशीषः। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। कृषक प्रयाण संदर्भे दिल्ल्यारक्षिबलस्य संयुक्तायुक्तेन कथितं यत् कृषक संघटनैः विभिन्न वार्तासु या सहमति जाता तस्याः उल्लङ्घनं कृतं, तथा च उपद्रविणः आरक्षिणाम् उपरि प्रहारम् अपि कृतवन्तः। अस्यां हिंसघटनायां 63 भटाः व्रणिताः। उनकी तरफ से ये पूरा आश्वासन था कि ये चीजें सब सही चलेंगी। जो उग्र किसान थे उन्होंने क्या किया, उन्होंने ट्रैक्टर से लोगों को, पुलिस वालों को, सुरक्षा बलों को कुचलने की कई जगह कोशिश की गई। बैरिकेड्स तोड़ दिए गए। जो हमारे बसेज थी, पुलिस की बसेज थी, उनको तोड़ दिया गया और इस तरीके से व्यापक पैमाने पे तोड़फोड़ की और नुकसान किया। कई राउंड की मीटिंग इसलिए की गई थी कि जब इस तरह के डेमोन्स्ट्रेशन होते हैं तो एक ट्रस्ट भी होता है, जिसमें ये होता है कि जब बड़े पैमाने पे कई मीटिंग्स का दौर चला है और बड़े बड़े जो नेता थे, किसान नेता, वो भी इन मीटिंग्स में शामिल थे और उन्होंने आश्वासन दिया था और कंटिन्यूस ये आश्वासन दिया गया कि हम इस रूट को फॉलो करेंगे। जो इसमें नुकसान हुआ है और जिस तरह से असॉल्ट हुआ है पब्लिक सर्वेंट्स के ऊपर, जो पुलिस बल के ऊपर, उसमें जो भी लीगल एक्शन बनता है वो निश्चित तौर पर लिया जाएगा। दिल्ल्यां कृषकाणां ट्रैक्टर यान यात्रायाम् अराजकता विहिता, येन च सम्पूर्णः अपि देशः स्तब्धो वर्तते। गतिनिरोधकाः त्रोटिताः, आरक्षकबलेषु च आक्रमणं कृतम्। आन्दोलने देशस्य सार्वजनिकसम्पत्तेः च हानिः अभूत्। सम्पूर्णराजधानीं चापि दण्डबलेन बाधयितुं प्रयासाः विहिताः। अत्रान्तरे च दिल्ल्यारक्षिभिः ससंयमम् आचरितम्। कृषकान्दोलनकारिभिः च प्रोक्तं यत् हिंसायां वयं सम्मिलिताः न आसन्, परन्तु एतेषाम् अनुरोधे एव यात्रा इयम् आरब्धा आसीत्, यत्र अराजकता हिंसा चापि अभूत्। केन्द्रीय गृहमन्त्री अमितशाहः राष्ट्रिय राजधान्यां दिल्ल्यां कृषक प्रदर्शनेन समुपजातस्थितेः समीक्षां कृतवान्। उपवेशनेऽस्मिन् केन्द्रीय गृहसचिवं समेत्य दिल्ल्यारक्षिबलायुक्तः अन्ये च वरिष्ठाधिकारिणः सहभागं कृतवन्तः। श्रोतोभिः संसूच्यते यत् उपवेशने अस्मिन् राष्ट्रिय राजधान्यां दिल्ल्यां अर्धसैनिकबलानां संख्यां विवर्धयितुं निर्णयो जातः। अन्ताराष्ट्रीय मुद्रा कोषेण प्रसारितम् अस्य वित्तीयवर्षस्य आर्थिकपरिदृश्यम्। तेन संसूचितं यत् अस्मिन् वित्तीयवर्षे भारतस्य आर्थिक प्रगतौ अभूतपूर्ववृद्धिः भविष्यति। 11.5 अनुमानं कृतम्। भारतं च पुनरपि सर्वाधिक तीव्रगत्या आर्थिक प्रगतिपदं प्राप्स्यति। ध्यानास्पदं तथ्यमिदं यत् द्वितीय विश्वयुद्धानन्तरं वैश्विक अर्थव्यवस्था विगत वर्षे न्यूनतमा आसीत्, परन्तु अस्मिन् वर्षे भारतस्य अर्थव्यवस्थायां वृद्धिः भविष्यति।
ह्यः गणतन्त्रदिवसस्य उपलक्ष्ये राष्ट्रपति भवने एट होम इत्यस्य कार्यक्रमस्य आयोजनम् अभवत्। कार्यक्रमेऽस्मिन् उपराष्ट्रपतिः, रक्षामन्त्री, विधिमन्त्री, सूचना प्रसारण मन्त्री प्रभृतयः मन्त्रिणः सहभागितां कृतवन्तः। तिसॄणां सेनानां प्रमुखः चीफ ऑफ डिफेंस स्टाफ विपिन रावतः अपि कार्यक्रमे उपस्थितः आसीत्। सम्प्रति एकः अल्पविरामः। द्विसप्ततितमे गणतंत्र दिवस समारोहे भारतस्य सैन्यशक्तेः सांस्कृतिक विविधतायाः सामाजिक आर्थिक समुन्नतीनां दृश्यानि राजपथे दृष्टिपथे आगतानि। जलस्थल वायुसेनाभिः सह राजपथे अर्धसैनिकदलानि अपि स्वक्षमतायाः प्रदर्शनम् अकुर्वन्। अत्रावसरे राष्ट्रस्य युवानः अपि शौर्यं प्रदर्शितवन्तः। राष्ट्रपत्या रामनाथ कोविंदेन पथप्रयाणस्य अभिवन्दनं स्वीकृतम्। अस्मिन् वर्षे सैन्यप्रयाणे न कश्चिदपि वैदेशिको मुख्यातिथिः आसीत्। राजपथे आयोज्यमाणस्य पदसञ्चलनस्य नेतृत्वं लेफ्टिनेंट जनरल विजय कुमार मिश्रवर्येण कृतम्। कार्यक्रमे बांग्लादेशस्य सशस्त्र सेनानां 22,100 सैनिकानां पदसञ्चलनं दलं वैशिष्ट्यं भजते स्म। अस्मिन् दले बांग्लादेशस्य जलस्थल वायुसैनिकाः भागं गृहीतवन्तः। एतस्य नेतृत्वं लेफ्टिनेंट कर्नल अबू मोहम्मद शाहनूर शावोन, डिप्टी लेफ्टिनेंट फरहान इशराकः, फ्लाइट लेफ्टिनेंट सिबत रहमान इत्येतैः कृतम् आसीत्। ध्यानास्पदं तथ्यमिदं यत् कोरोना महामारीं निध्याय अस्मिन् वर्षे सैन्यप्रयाणमार्गः अल्पीकृतोऽस्ति। युगपदेव अस्मिन् वर्षे गणतंत्र दिवस समारोहे प्रायः 25,000 दर्शकाः एव प्रवेशाय समनुमताः आसन्। गणतंत्र दिवस प्रयाणे आहत्य समस्त देशस्य 32 दृश्याणि भागम् अभजन्। येषु 17 दृश्याणि राज्याणां केन्द्रशासित प्रदेशानां वर्तन्ते। तत्रैव 9 दृश्याणि विभिन्न मन्त्रालयानां विभागानां अर्धसैनिकबलानां च आसन्। अत्र 6 दृश्याणि रक्षा मन्त्रालयस्य अपि आसन्। गणतंत्र दिवसस्य समारोहे राजपथे देशस्य युवशक्ति प्रदर्शकस्य राष्ट्रिय सैन्य छात्रम् इत्यस्य पदसञ्चलनं जातम्। अस्मिन् व्यूहे देशस्य सर्वेषां निदेशालयानां छात्राः स्वनिदेशालयस्य प्रतिनिधित्वं कृतवन्तः। राजपथे आयोज्यमाणे कार्यक्रमे यदा वैमानिक प्रदर्शनं प्रारब्धं तदा सर्वाधिक आकर्षणस्य केन्द्रम् आसीत् राफेल योद्धविमानानि। भारतीय रक्षादलस्य सुदृढप्रहरिणा अनेन विमानेन स्वीयं कौशलं प्रदर्शितम्। तदा सर्वैः जनसामान्यैः करतलध्वनिना इदं श्लाघितम्। राजधानी दिल्लीं समेत्य देशस्य विविध राज्यानां केन्द्रशासित प्रदेशानां राजधानीषु चापि गणतंत्र दिवसम् उपलक्ष्य भव्य पथ प्रदर्शन यात्रा विविध कार्यक्रमाश्च आयोजिताः। जनकल्याण कार्यक्रमाश्च अपि आरब्धाः। राजपथे उत्तराखंड, महाराष्ट्र, तमिलनाडु, त्रिपुरा, पश्चिम बंगाल, सिक्किम, दिल्ली, कर्नाटक, केरल राज्यैः साकम् अरुणाचल प्रदेशस्य अपि दृश्याणि प्रस्तुतानि। राजपथे सूचना प्रसारण मन्त्रालयस्य दृश्यानि आकर्षण केन्द्राणि आसन्। अस्य विषयवस्तु वोकल फॉर लोकल इति आसीत्। आत्मनिर्भर भारताभियानान्तर्गतं देशे स्वदेशी उत्पादानां सौन्दर्यम् अत्र प्रदर्शितम्। New India. The tableau showcases a mass movement to encourage products built, innovated and marketed by Indians. कोविड-19 इति वैश्विक संक्रमणं विरुध्य देशव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं साम्प्रतं यावत् 20 लक्षाधिक लाभार्थिभ्यः इदं सौविध्यं सुलभायितम्।
केन्द्रीय स्वास्थ्य मन्त्रालयेन समुदीरितं यत् विगते अहोरात्रे 64,700 सत्रेषु नैकेभ्यो जनेभ्यो इदं सूच्यौषधं प्रदत्तम्। कर्णाटक राज्ये सर्वाधिकं 31,000,000 संख्याकेभ्यो जनेभ्यः संक्रमण प्रतिरोधी सूच्यौषधम् इदं प्रदत्तम्। ततो अनन्तरं क्रमशः ओडिशा, राजस्थान, आन्ध्रप्रदेश, महाराष्ट्र, तेलंगाना राज्येषु सूच्यौषधं जनसामान्येभ्यः उपायनीकृतम्। अपरतः कोविड-19 इति संक्रमणात् प्रत्यवाप्तिमितिः 96.09% यावत् विवर्धिता। स्वास्थ्य मन्त्रालयानुसारं 3,00,000 संख्याकाः जनाः इदं संक्रमणं पराजितवन्तः। अपि च निरन्तरं कोरोना संक्रमणस्य सक्रिय प्रकरणानि अपचीयन्ते। साम्प्रतं यावत् देशे 77,000 संख्याकानि सक्रिय प्रकरणानि सन्ति। अन्यच्च मृत्युप्रकरणेष्वपि अपचितिः विवर्धते। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।